इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुरुषोत्तम शर्मा। गुजरातस्य अहमदाबाद विमानपत्तनस्य समीपे मेघानी नगरक्षेत्रे अद्य लंदन नगरं प्रति गच्छत् एयर इंडिया यात्रिविमानं दुर्घटनाग्रस्तम् अभवत्। नागरविमानन मन्त्रालयेन नियन्त्रणकक्षं स्थापितं साहाय्योद्धारप्रयासाः प्रचलन्ति। अहमदाबादतः यात्रिणां सौविध्याय रेलविभागः 2 विशेषरेलयाने चालयिष्यति। राष्ट्रपतिः प्रधानमन्त्री च दुःखदविमानदुर्घटनायां दुःखं प्रकटितवन्तौ। ऋतुविज्ञानविभागेन दिल्ली पंजाब राज्ययोः केषुचित् भागेषु तापतरङ्गस्य स्थितेः रेड अलर्ट सञ्चेतना प्रसारिता। अद्य कर्णाटकस्य अनेकेषु मण्डलेषु प्रचण्डवृष्टिः अपि भविष्यति। क्षेत्रे समेधमानापीडस्य अनन्तरम् अमेरिकादेशेन पश्चिम एशियातः अनावश्यककर्मचारिणः प्रत्यावर्तिताः। अपि च FIF हॉकी प्रो लीग इत्यस्यां क्रीडायां नीदरलैण्डदेशे भारतम् अद्य सायङ्काले अर्जेण्टिनादलेन सह स्पर्धिष्यति। अथ वार्ताः विस्तरेण। लंदनं प्रति गच्छत् एयर इंडिया समवायस्य यात्रिविमानम् अद्य गुजरातस्य अहमदाबाद विमानपत्तनं समीपं मेघानी नगरक्षेत्रे दुर्घटनाग्रस्तम् अभवत्। नागरिकोड्डयन महानिदेशालयस्य अनुसारं विमाने 42 जनाः आसन्, येषु 2 चालकौ 10 चालकदलसदस्याः च सम्मिलिताः आसन्। यात्रिषु 69 भारतीयाः, 53 ब्रिटिश राष्ट्रियाः, 1 कनाडादेशीयः, 7 जनाः पुर्तगालदेशीयाः च आसन्। अहमदाबादतः लंदन नगरं प्रति प्रचलित उड्डयन संख्या AI-171 इति विमानयाने आसन्। व्रणिताः समीपस्थेषु चिकित्सालयेषु नीताः। नागरविमानन मन्त्रालयेन सूचितं यत् विवरणानां समन्वयनार्थं मन्त्रालये एकः परिचालन नियन्त्रणकक्षः सक्रियः कृतः, यस्य सम्पर्कसङ्ख्या 011324610843 अथ 9650391859 इति वर्तेते। अपि च उक्तं यत् मन्त्रालयः सर्वेषां प्रभावितानां कृते आपत्सहायतायै पूर्णसहयोगाय च प्रतिबद्धः अस्ति। अहमदाबाद विमानस्थानके यात्रिणां प्रश्नानां सहायतायाः कृते 919774111327 इति समर्पितः हेल्पलाइन संख्या स्थापिता अस्ति। एयर इंडिया इत्यनेन अधिकाधिकसूचनां प्रदातुम् अन्यः यात्री हॉटलाइन संख्या 180056914444 इत्यपि स्थापितः अस्ति। एयर इंडिया विमानदुर्घटनायाः अनन्तरं विमानदुर्घटना अन्वेषणाभिकरणस्य निदेशकः अनुसन्धानम् एकः गो इति दलं च अहमदाबाद नगराय मार्गे स्तः। सूचनां प्राप्य तत्क्षणमेव अग्निशामकदलानि, आरक्षिदलानि च दुर्घटनास्थलं प्रति प्रेषितानि। गांधीनगरतः दुर्घटनास्थलं प्रति 90 कर्मचारिणां राष्ट्रिय आपत्प्रतिक्रियाबलस्य 3 दलानि नियोजितानि। वडोदरातः NDRF इत्यस्य 3 दलानि अपि प्रेषितानि। व्रणितानां चिकित्सायै अहमदाबाद सिविल चिकित्सालयं प्रति स्थानान्तरणं कृतम्। सम्प्रति दुर्घटनायाः कारणं ज्ञातुम् अग्रिमान्वेषणं प्रचलति। दुर्घटनास्थलं प्रति गच्छन्तः सर्वे मार्गाः उद्धारसहयोगकार्यक्रमयोः सौविध्याय पिहिताः सन्ति। एयर इंडिया इत्यनेन उक्तं यत् ते विवरणं निश्चयं कुर्वन्ति। अहमदाबादे दुःखद विमानदुर्घटनायाः विषये राष्ट्रपतिः द्रौपदी मुर्मुः शोकं प्रकटितवती। सोशल मीडिया इत्यत्र एकस्मिन् सन्देशे तया उक्तं यत् एषा हृदयविदारक घटना अस्ति। तस्याः संवेदनाः, प्रार्थनाश्च प्रभावितजनैः सह सन्ति। राष्ट्रपतिः अवदत् यत् अस्मिन् अवर्णनीय शोककाले राष्ट्रं तैः सह अस्ति। प्रधानमन्त्रिणा नरेन्द्रमोदिना दुर्घटनात् शब्दात् परं हृदयविदारकम् इति उक्ता। श्रीमोदी अवदत् सः मन्त्रिभिः अधिकारिभिः सह सम्पर्के अस्ति, ये प्रभावितानां सहायतार्थं कार्यं कुर्वन्ति। अस्मिन् दुःखदकाले प्रभावितानां सर्वेषां सह तस्य संवेदनाः सन्ति। अहमदाबाद नगरे एयर इंडिया विमान दुर्घटनायाः विषये प्रधानमन्त्री, केन्द्रीय गृहमन्त्री अमित शाह, नागरिक विमान मन्त्री राममोहन नायडू च वार्तालापं कृतवन्तः।
प्रधानमन्त्रिणा प्रभावितेभ्यः शीघ्रं सर्वसम्भव साहाय्यं प्रदातुं निर्दिष्टम्। श्री नायडू अवोचत् यत् सम्बद्धसंस्था सक्रियतायै सञ्चेतिताः। मन्त्रालयेन स्थितेः निरीक्षणं क्रियते। साहाय्योद्धारबलानि च कार्याचरणे संलग्नाः वर्तन्ते। अत्रान्तरे गृहमन्त्रिणा अमितशाहेन गुजरातस्य मुख्यमन्त्रिणा गृहमन्त्रिणा च साकं संवादो विहितः। गुजरातस्य मुख्यमन्त्रिणा प्रभावितेभ्यः उपचाराय चिकित्सालयं प्रति नेतुं ग्रीन कोरिडोर अर्थात् निर्बाध परिवहनस्य व्यवस्थायै निर्देशाः प्रदत्ताः। अस्माकं वार्ताहरेण सूचितं यत् भारतीय सैन्यबलेन अहमदाबाद स्थितं कैंट परिषद विमानदुर्घटनायां प्रभावितानां सर्वसम्भव सहायतायै उद्घाटितम्। CISF बलेन अपि आपत्साहाय्यं प्रदीयते। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः वेबसाइट www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन AIR मोबाइल ऐप इत्यत्र अपि उपलब्धो भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी राष्ट्रम् आत्मनिर्भरतां प्रति प्राविधिकोन्नतां च महत्वपूर्णभूमिकायै भारतस्य युवनवोन्मेषकाणां प्रशंसाम् अकरोत्। डिजिटल इंडिया इत्यनेन युवानः नवोन्मेषस्य लाभाय सशक्ताः कृताः, येन विगतेषु 11 वर्षेषु भारतस्य वैश्विक प्रौद्योगिकी महाशक्तिरूपे सुदृढा स्थितिः सञ्जाता। माईगॉव इंडिया द्वारा सोशल मीडिया पोस्ट इत्यस्य उत्तरे श्रीमोदी अवदत् यत् प्रौद्योगिक्याः शक्तेः लाभेन जनेभ्यः बहुलाभो जातः। अल्पसंख्यक कार्यमन्त्री किरेन रिजिजू अद्य नवदिल्ल्यां राजघाटस्थले लोकसंवर्धन पर्वणः उद्घाटनम् अकरोत्। अस्मिन् कार्यक्रमे सबका साथ सबका विकास सबका विश्वास सबका प्रयास इत्यस्य अन्तर्गतं सर्वकारस्य प्रमुखयोजनानां कार्यक्रमाणाम् उपलब्धीनां च प्रदर्शनं विधास्यते। अस्मिन् अल्पसंख्यक समुदायानां विशेषतया शिल्पिनां पारंपरिक शिल्पकाराणां च आर्थिक सशक्तीकरणस्य दिशि सर्वकारस्य निरन्तरप्रयासेषु अपि चर्चा भविष्यति। संवाददातृभिः सह संवादे श्री रिजिजू अवदत् यत् ग्रामाणां श्रमिकेषु बहु प्रतिभा वर्तते। तेषां हस्तनिर्मितकलाः आपणं यावत् प्रापयितुं मञ्चः निर्मितः। तेन उक्तं यत् अनेन कार्यक्रमेण विविधराज्यानाम् उत्पादनात् एकतः अपरं यावत् प्रापयितुम् अपि साहाय्यं भविष्यति। सर्वकारस्य विविधपक्षाणां प्रस्तुतिम् अतिरिच्य अस्मिन् कार्यक्रमे पारम्परिककलाः यथा हस्तशिल्पः, चर्मशिल्पः, काष्ठकला, बनारसी ब्रोकेड, फुलकारी इत्यादीनां प्रदर्शनी अपि भविष्यति। सममेव कार्यक्रमे देशस्य विविधभागेभ्यः समागतैः लोककलाकारैः सांस्कृतिक प्रदर्शनानि अपि करिष्यन्ते। कार्यक्रमस्य समापनं रविवासरे भविष्यति। केन्द्रीय कृषिमन्त्रिणा शिवराज सिंह चौहानेन उक्तं यत् विकसित कृषि संकल्पाभियानेन वैज्ञानिकानुसन्धानस्य वास्तविकस्तरस्य कृषेः च अन्तरं सफलतापूर्वकं दूरीकृतम्, येन स्थिर लाभदायक निर्यातोन्मुखी भारतीय कृषिक्षेत्रस्य मार्गः प्रशस्तो जातः। विकसित कृषि संकल्पाभियानस्य समापनावसरे गुजरातस्य बारडोली इत्यत्र कृषक सम्मेलने तेनोक्तं यत् व्यापकस्य विकसित भारत अभियानस्य महत्वपूर्ण भागस्य रूपे विकसित कृषि संकल्पाभियानस्य अन्तर्गतं वास्तविकस्तरस्य कृषेः पारंपरिक रीत्या सह वैज्ञानिकानुसन्धानस्य एकीकरणे बलं प्रदत्तम्। अस्य मासस्य 21 दिने अन्ताराष्ट्रिय योग दिवसस्य आयोजनं भविष्यति। प्रातः 6:30 पादोन 8 यावत् सामान्य योगाभ्यासः 1,00,000 कार्यक्रमेषु भविष्यति। केन्द्रीय आयुष मंत्री प्रतापराव जाधवः भारते विश्वस्तरे च योगं परिवर्तनकारी स्वास्थ्याभ्यासस्य रूपे समेधितुं मोदी सर्वकारस्य निरन्तर प्रयासान् प्रकटितवान्। आकाशवाण्या सह संवादे आयुषमन्त्रिणा विगतेषु 11 वर्षेषु केन्द्रसर्वकारस्य उपलब्धिविषये वार्ता कृता, यत्र 14,200 आयुषमन्त्रालयस्य निर्माणम् आरभ्य जगति अन्ताराष्ट्रिय योग दिवसस्य आयोजने महत्वपूर्णा भूमिका अस्ति इति वार्ताः।